को नीचे रख लीजिए आराम से और आंख बंद कर लीजिए, ताकि ये शक्ति आपके शरीर में जाके दिव्य रूप से काम कर सके। ऐसे बैठ जाइए। ओम ओम ओंकार रूपम त्रिभुवन जयदा शक्ति रूपम प्रचंडम नानानानामनंतम निज निज निजितां निर्भया निर्मलांगी मम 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 मोक्ष रूपम सकल जयकरम सर्वलीला प्रसिद्धं प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे शं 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 सिद्धिदाता हर हर हरति सर्वपापं हरन्ति अं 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 अङ्ग अङ्गे अमलदलयुतम् अङ्गरूपार्तयन्ति आं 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 अन्तरिक्षे अगमगमकरम् अर्चितम् आदिशक्ति प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे इं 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 ईश परं परमसिद्धिदम् आदिमाता कुमारी उं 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 ऊर्ध्वरूपम् अकलकलिनितम् आदि ब्रह्मांड मंडे रम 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 राजलीला रमणि तरते रूपरम्बा रमन्ती प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे राम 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 रुद्रराणी रिरिरिरिरितां रक्तवेषं धरन्ती लं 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 लोललोलं ललिललिलितां लोकलीलाललामं लं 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 लब्धिदाता धलि धलि धलिता दुर्गतिं घोरदुष्टं प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे ऐं ऐं ऐश्वर्यमाता त्रिभुवनचिता निर्गुणानन्तशक्ति ॐ ॐ ओंकारयुक्तं सकलसिद्धिकरं देवदेवेन्द्र वन्द्ये अं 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 आदिमाता अमरतवरम् आदि ब्रह्मादिमर्त्ये प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे कं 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 कालयिन्ते कलिमलरहिते कामना कर्म सिद्धि खं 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 खड्गहस्ते खलबलहतयो खण्डिता खर्पपूरं गं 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 गौरवर्णं गजगं गजनतगमनं गर्जितां सुघोषशब्दे प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे। तं गाय दैत्यै गगगगडितं गर्गरं घोररूपेण नं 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 रूपे नणि नणि नणितां दीनचेन्द्रो डणन्ती चं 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 चक्रहस्ते चुरि चुरि चुरितां कष्टकं चूर्णयन्ति प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे छं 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 छत्रमण्डे शिरमुकुटधरं शोभितं चन्द्रबिम्बं झं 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 जोगमाया जय जय जयतां युग्मरूपे भवानी झं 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 झुम्बरुम्ले झम झम झटितां झोट झूटे झुटन्ती प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाद तत्त्वे झं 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 नादबिन्दे नडि नडि नडितां दुष्टकष्टानडन्ती टं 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 टोपपूरे त्रिभुवनतरसे त्राटटङ्कारबाणं ठं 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 ठोर ठोरे ठह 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 कं घोर घोरे गुगन्ती प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे ढं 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 ढाकढोरे डह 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 कं द्रोट द्रोटा करन्ती डं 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 डुङ्कमण्डे डड डड डडितो ढुण्डडा ढाडयन्ती नं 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 नार्यराडे रण रण रणिता दुष्टपापं दुरन्ती प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथ तत्त्वे तं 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 तत्त्वमाया त्रिगुणगुणमयी ताडता भूतचक्रं तं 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 थूललोके थुन थुन थुनितां सर्वदेवास्तुनन्ति दं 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 दीर्घरूपं दुरि दुरि दुरितां दुष्टपापं दुरन्ति प्रं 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 पद्मदेवी प्रकटकटमयं वन्दितं नाथ तत्त्वे दं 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 धर्मदीपे धर धर धरणिं धारिते धर्मवृद्धिं नं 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 नर्कहन्ति निर्मलपटधरं मोक्षमण्डानतत्त्वं प्रं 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 पद्मधारी पृथुलदमलमयं। पद्मपद्मासनस्ते प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नादतत्त्वे फं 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 फोजमध्ये जय जय जयदा शक्ति सामर्थ्यदाता बं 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 बालरूपे बह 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 के बाललीला करन्ति बं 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 ब्रूहुमध्ये भज भज भजतां शोभि सिन्दूरबिन्दे प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे मं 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 माल्यपुष्पे मृगमदरचितां भौक्तिके शोभ्यमानं यं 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 ज्योतिरङ्गे जगि जगि जगितां ज्योतिकं तर्बरूपे रां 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 रक्तवर्णं रचि रचि रचितां रक्तरक्तारुणन्ति प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे लं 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 लोकमाता त्रिभुवनजननी ब्रह्मविष्णुर्जनन्ती बं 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 वेदशक्तिर्विमलवरवरं वज्रवज्राङ्कुशीलं शं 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 शम्भुरूपी शिखरगिरिमयं शङ्करी शङ्करन्ती प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे शं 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 शीलमण्डे षटदलरचितां दर्शनं खड्गपालं शं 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 सिद्धशक्ति शुक्लपदभवे सिद्धयोगं भजन्ति हों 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 कारणादे हरि हरि शिवभे सर्वपूज्ये प्रपूज्यं प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे शं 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 क्षोभ क्षोभं षटमत्तजयता दुष्टदण्डे प्रचण्डे क्रों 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 कालपन्ते किलि किलि किलिके किल्कमन्त्रे समन्त्रे प्रां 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 षट्ककोणे षट्दल जपते क्रूरतापे दयन्ती प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे ग्रं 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 गोलचक्रं गुरु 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 ते गर्ज गर्जन्ति गर्जे झं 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 ज्वालमाला ज्वल ज्वल जलितां ज्योति ज्वाला स्वरूपं त्रं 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 ताडि ताडि तड तड तडितां तारिता मन्त्रतन्त्रे प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे द्रं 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 द्रावयन्ति सकलभयभयान् भूर्यपद्मा भजन्ति प्रं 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 पारिजातै परमसुखविदे पूज्यते पद्मदेवी भ्रं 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 भूतमाता भ्रमण भवहते ज्ञानदे गौरमङ्गं प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे म्रं रं रं मन्त्रमूर्तिर्मुगतपदमयम् अर्चितं योगपन्थे यां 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 ज्योतिमूर्ति घटवरकमले चक्रपात्रे स्वरूपा श्रं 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 सिद्धियोगे कनकघटपटे पार्श्वनाथ प्रतापात् प्रं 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 पद्मदेवी प्रकटवटमयं वन्दितं नाथतत्त्वे रां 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 ह्रीं यबीजं श्रिय श्रिय शिपदं ह्रीं कार जाप्यम् ॐ रां श्रीं क्लीं कमलस्थितकरे सर्वजाप्यं जपन्ति ओंकारे सर्वबीजे समरनितनिते भावनामक्षरीणं प्रं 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 पद्मदेवी प्रकटघटमयं वन्दितं नाथतत्त्वे आद्येशे चित्तभ्रमणन्तगुण भगवती भगवन् ज्योतिर्मयम् आनन्दे युक्तभक्तिवन्तकमलायुक्तस्वरूपोन्नतं कृष्णचन्द्रविभूषणं गुणवतं त्रैलोक्यमाता सती ज्ञानादिमुनिचन्द्रनाथ भजति ते मर्चिता लीलामयं रुद्राणि जगरूपरम्भमती त्रैलोक्यदेवीश्वरी ब्रह्मा विष्णु महेश जन्महरणि युग्मेव योगेश्वरी मातङ्गी त्रिगुणादिनन्त विमला वाक्यन्त वागेश्वरी भगवती मुनिचन्द्रमात्मधुमती मानन्द आदीश्वरी जगदम्बा युगयोगिनी जयवतं मुक्तामणिभूषणं खड्गप्रवित्रशूलचक्रमुग्रपतिमारूढरक्ताम्बरी दैत्येन्द्रहतरक्तबीजमतनी देव्येन्द्रधाता सुखम् आनन्दी मुनिचन्द्रनाथ निजत नितजव्यं। मुक्ते पदं दायिनी विविधनीतियुतं जगवल्लभं भगवती कीर्ति बहुतपते जयं दुरितपापहरम् अमरापदं मुनिभिश्चन्द्रकला कमलायुतम्। ॐ ह्रीं पद्मावती ॐ आं क्रों ह्रीं श्रीं ऐं क्लीं भगवती पद्मावती जगज्जननी सर्वमङ्गलकारिणी सर्वसिद्धिप्रदायिनी श्रीमन्माणिक्यरश्मि फणफणमुकुटे पद्मपत्रायताक्षी रां ह्रीं रोङ्कारनादे हसिते हन्नहट्टहासे रां ह्रीं रों रं वहन्त वरवरचरणे धारिणे वज्रहस्ते पद्मे पद्मासनस्ते प्रहसितवदने देवी मां रक्ष पद्मे। शां शीं शूं शों क्षः क्षमलवरयुते पिण्डबीजत्रिनेत्रे क्षां शीं शीं क्षिप्र क्षिप्रे तुरतुरगमने नागिनी नागपाशे शां शीं शूं शैं क्षः दिक्षु शुभितदसति वन्दं वज्रहस्ते रौद्रे त्रैलोक्यनाथे प्रहसितवदने देवी मां रक्ष पद्मे। ग्रां ग्रां ग्रों घोररूपे गिनि गिनि गिनिते घण्टहोङ्कारनादे क्लीं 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 गुटीना गुलु गुलु गुलुते धर्म धर्म प्रमत्ते गं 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 युग्मयन्ती दह दह पच मे कर्म निर्मूलयन्ती दुष्टे दुष्टप्रहारे कः कः वदने देवी मां रक्ष पद्मे। क्षम्मं ग्लौं मन्त्रमूर्ते फणिगणनिलये डाकिनी स्तम्भकारी ब्रां ह्रीं ह्रूं रः भ्रमन्ते भुवि रवि भुवि ते भूरि भूम्येकवादे किं किं बिम्बं प्रचण्डे स्थिरवश कामिनी मोहपासे ओंकारे मन्त्रमूर्ते सुषुमगणयुते देवी मां रक्ष पद्मे। ग्रां ग्रीं ग्रों पद्महस्ते गुरुकुलमतने डाकिनी सिंहनादे हं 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 वायुवीः अगः असते हन्महाटहासे क्लीं क्लीं ग्लीं ब्लीं प्रचण्डे चलि चलि चलिते चालिनी वज्रहस्ते यं यं रं बं कराले मनु मनु मनुते देवी मां रक्ष पद्मे। ब्रां ह्रीं ब्रूं मर्दमर्दे प्रहण चपले सम्बिनी कामरूपे श्रां श्रीं श्रों वज्रहस्ते मणिमुकुटमये घोतिदंष्ट्राकराले ब्लां ब्लीं ब्लूं ब्रह्मसूत्रे ज ज ज जय ये कालिनी कालमुद्रे दिव्ये दिव्यावतारे कुरु कुरु वदने देवी मां रक्ष पद्मे। म्लां ब्लीं लों दिव्यरूपे चुरु चुरु चुरुते चारुणी चारुनेत्रे श्रीं ह्रीं क्लीं कारपिण्डे लललललवणे पद्मिनी लम्बजिह्वे पादं बाहुं सहस्रे कलकलरहसे मात्रमाकाशभावी जां जां झ नागकन्ये त्रिभुवनविजये देवी मां रक्ष पद्मे। ॐ ब्लं ह्रीं बां वज्रहस्ते गम गम गमने कमनीमन्तरिक्षे पद्मे पद्मप्रभासि सुरगणनमिते पद्मपत्राचनेत्रे क्लीं ग्लौं क्लीं ग्लीं रभेच्छेत् कुरु कुरु वदने तन्महाटासहसे बं हं सं शान्तिबीजं प्रहसितवदने देवी मां रक्ष पद्मे। गों हं सं पद्मजाप्ये लह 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 सहिते रक्तपद्माववर्णे ध्रुं भीं ह्रीं मोहनीये हिलि हिलि रमणे मर्द मर्द प्रमर्दे दुष्टे नीकान्धकारे दह दह दहने ॐ ललाटायताक्षी रां ह्रीं रों हं प्रसन्ने प्रहसितवदने देवी मां रक्ष पद्मे, देवी मां रक्ष पद्मे, देवी मां रक्ष पद्मे।